गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अत्र आत्मा एक एव आसीत्, अद्वितीयम् आसीत्। सः लोकानां सृष्टिमारभत। लोकाः, लोकेषु जीवाः, लोकेषु देवाः, लोकपालक एतत् सर्वम् अत्र तात्पर्यं सर्वमपि जगत् ईश्वरेणैव निर्मितम् इत्यर्थः। परमात्मनः सकाशात् जाते जगति लोकाः सन्ति। लोकः इत्युक्ते भोगस्थानम् इत्यर्थः। कश्चन लोकः कर्मस्थानमप्यस्ति। भूलोकः कर्मस्थानम्। अत्र नूतन कर्म अनुष्ठातुं शक्यते। कर्म कर्तारः अपि सन्ति। कर्मफलदातारः देवाः अपि सन्ति देवतारूपेण। अतः विविधजीवाः, विविधलोकाः अत्र उत्पन्नाः दृश्यन्ते। एतेषां किञ्चित् वर्णनं क्रियते। सृष्टेः अत्र पश्य, सृष्टिप्रक्रिया विविधदृष्टिभ्यः अवगन्तुं शक्या। आदौ परमात्मनः सकाशादेव जगज्जायते इत्युक्ते परमात्मनि जगदध्यस्तम् इत्येव अर्थः। परमात्मनः अद्वितीय परमात्मनः सकाशात् जगज्जातम् इत्युक्ते वस्तुतः एव जगज्जातम् इति जगतः सृष्टौ तात्पर्यं नास्ति। यथा सुवर्णात् जायमानानि आभरणानि सुवर्णात् जनित्वा सुवर्णरूपेण स्थित्वा सुवर्णादेव स्थितिम् अनुभूय पुनः सुवर्णात्मना एव तिष्ठन्ति। सुवर्णात्मना इत्युक्ते सुवर्णमेव प्रविलयं गच्छन्ति। प्रविलयम् इत्युक्ते सुवर्णात्मना एव तिष्ठन्ति, सुवर्णात् पृथक् न तिष्ठन्ति इत्येव अर्थः। पृथक् प्रतीतिरपि न भवति। अत्र जगत्सृष्टेः मुख्यतात्पर्यं सर्वं यस्मात् जायते तत्स्वरूपं न मुञ्चति, तत्स्वरूपात्मना अधुनापि भवति, सदा भवति। जगत् केवलं प्रतीतिः, व्यावहारिकदृष्ट्यैव प्रतीतिः, स्वदृष्ट्या ब्रह्ममात्रं तिष्ठति इति सृष्टेः मुख्यं तात्पर्यं। किन्तु कर्मकाण्ड अत्र पश्य, अस्य सृष्टेः अत्र पश्य, सृष्टि विविधकोणेभ्यः विव्रियते। कर्मकाण्डदृष्ट्या, उपासनाकाण्डदृष्ट्या, पुनः वैराग्यार्थं च। अत्र पश्य, कर्मकाण्डदृष्ट्या, उपासनाकाण्डदृष्ट्या, ज्ञानकाण्डदृष्ट्या सृष्टिः त्रिविधा भवति। त्रिविधा सृष्टिरपि कदाचित् विविधदृष्टीनां सम्मिलितरूपापि दृश्यते। वेदान्तिभिः अवगन्तव्यं, जगत् परमात्मनः जायते इत्युक्ते परमात्मनि अध्यस्तमित्येव अवगन्तव्यम्। अध्यस्तत्वात् इदु अध्यारोपदृष्ट्या यस्मात् जायते तत् स्वरूपं न जहाति, तेन ब्रह्मैव यत् मूलकारणमेव सत्यं ब्रह्मत्वं तत्र कल्पितम् इति। यत् जगद्रूपेण प्रतीयते वस्तुतः तद् ब्रह्मैव। जगद्रूप प्रतीतिः व्यावहारिकदृष्ट्यैव
अविद्यादृष्ट्या प्रतीतिः वास्तविकतया वस्तुतः तदपि नास्ति इति आदौ अध्यारोपः किमर्थः? ब्रह्म एव जगद्रूपेण प्रतीयते इति अध्यारोपः किमर्थः इत्युक्ते जगतः स्वातन्त्र्य अपनयाय। जगत् सामान्यतया जीवाः किं मन्यन्ते लौकिकाः, जगत् स्वयमेव तिष्ठति इति। जगत् स्वयमेव तिष्ठति, स्वयम् अस्ति इति मन्यन्ते। तस्य स्वयंता, तस्य स्वतः सिद्धता निषेधाय परमात्मनः सकाशात् जायते इत्युच्यते। परमात्मनः सकाशात् जायते इत्युक्ते तत् स्वतः सिद्धं न भवति इति आदनं। तत्र स्थितिकर्ता ईश्वरः एव। स्थितिकर्ता ईश्वरः परमात्मन्नेव तिष्ठति इत्युक्ते परमात्मैव जगद्रूपेण प्रतीयते, जगन्नाम सृष्टेरनन्तरमपि पृथक् नास्ति इति। यस्मात् जायते तत् ब्रह्मात्मना एव प्रतीयते, प्रतीतिकालेपि ब्रह्मस्वरूपं न मुञ्चति इति स्थिति उच्यते। प्रतीतिकालेपि वस्तुतः नास्ति, किन्तु ब्रह्मत्वमेव तस्य भवति इति। पुनः लयकाले, लय इत्युक्ते अत्र अपवाद एव। तस्य प्रतीतिः पुनः ब्रह्मण्येव लयमेति। ब्रह्मण्येव लयमेति इत्युक्ते अधुना जगत् निषिध्य जगतः अपवादं कृत्वा ब्रह्मत्वेनैव उपदिश्यते। आदौ ब्रह्म जगत्वेन जायते, प्रतीयते, अनन्तरं पुनः सः ब्रह्मैव जगत्वेन प्रतीयते इति हेतोः, इति कारणात् वास्तविकता वस्तुतः किं सिद्ध्यति? वस्तुतः ब्रह्मैव, ब्रह्मणः सकाशात् न किञ्चित् जातम् इति। आदौ जायते इति अध्यारोपदृष्टि, किन्तु तस्य तात्पर्यं किं? ब्रह्मैवास्ति अधुनापि, ब्रह्मणः सकाशात् किञ्चित् अन्यन्नास्ति इति अन्यत्वनिषेधायैव पुनः अपवादः क्रियते। अपवादस्य तात्पर्यं किम्? अन्यत्वनिषेधः। परमात्मनः सकाशात् जगन्नाम आदौ जगत् स्वयं नास्ति, द्वितीयं परमात्मनः सकाशात् जातमपि, परमात्मनः सकाशात् जातमिव प्रतीयमानमपि ब्रह्मैव। अत्र पश्य, जगति जगद्रूपेण प्रतीयमानमपि ब्रह्मैव, अद्वितीयब्रह्मणः सकाशात् न किञ्चित् तिष्ठति इति अन्यत्वस्य सर्वथा निषेधाय एकत्वमुच्यते। अन्यत्वस्य सर्वथा निषेधः कुतः? पूर्वम् अङ्गीकृतं तात्कालिकम् अध्यारोप्यैव अङ्गीकृतं, न तु वस्तुतः अङ्गीकृतम्। अध्यारोप्यैव अङ्गीकृतम्। अधुना निषेधः कः? पुनः ब्रह्मदृष्टि अवलम्बिते सति तद्ब्रह्मदृष्ट्या न किञ्चित् जातं। कुतः? जायमानं जातत्वेन यदुक्तं तदध्यारोपितमेव। जातत्वेन यदुक्तं जगत् ब्रह्मणः सकाशात् जातत्वेन यदुक्तं तस्य जगतः अस्तित्वसिद्धये नोक्तम्। अत्र पश्य, जगतः अस्तित्वसिद्धये सृष्टिर्नोच्यते। आदौ तस्य अस्तित्वं निराकृत्य प्रतीतिमात्रसिद्धये, अस्तित्वं निराकृत्य प्रातीतिकत्वसिद्धये अध्यारोपः क्रियते। अनन्तरं प्रतीतिरपि ब्रह्मणः एव प्रतीतिः, अत एव ब्रह्मैव, अधुनापि ब्रह्मैव इति तस्य प्रातीतिकरूपेणापि ब्रह्मत्वं न जहाति, तेन ब्रह्मत्वमेव तिष्ठति इति। अत्र अपनयो नाम किमपि वस्तुतः निषेधो नास्ति। कुतः? अध्यारोप्यैव सृष्टिरङ्गीकृता।
अत्र पश्य अध्यारोप्यैव यदा सृष्टिरङ्गीकृता अध्यारोप एव कल्पितः अपवादोपि कल्पितः अपवादोपि कल्पितः इत्युक्ते वस्तुतः अपनयः अनपेक्षितः वस्तुतः अपनयः कदा अपेक्षते यदा वस्तुतः एव जायते चेत् वस्तुतः अपनयः अपेक्षते वस्तुतः एव जायते चेत् वस्तुतः अपनयः अपेक्षते वस्तुतः न जातः अतएव अध्यारोप्यैव जन्म अंगीक्रियते अध्यारोप्य इत्युक्ते केवलम् अभ्युपगमः अंगीकारः एव शब्दमात्रेण वचनमात्रेण अंगीकारः अतः यस्मात् जायते जन्मनः पूर्वं किमासीत् ब्रह्मैव तद् ब्रह्मदृष्टिम् अवलम्बस्व ब्रह्मदृष्ट्यम् अवलम्बिते सति तस्मात् जातमिति यत् कल्पितं कल्पितं तु कल्पितमेव तिष्ठति कल्पितम् इत्युक्ते को अर्थः यस्मात् कल्प्यते यस्मिन् कल्प्यते तदेव अस्ति कल्पना नास्ति इत्यर्थः सुवर्णम् आभरणत्वेन कल्प्यते इत्युक्ते सुवर्णम् आभरणत्वेन कल्प्यते इत्युक्ते को अर्थः यत् कल्प्यते किं कल्प्यते सुवर्णं यत् कल्प्यते तदेव अधुनापि अस्ति यत् कल्प्यते तदेव अस्ति ततो भिन्नं नास्ति इति भिन्नत्वनिषेधायैव एवमुच्यते अतएव सुवर्णदृष्टिम् अवलम्बिते सति यत् जगत्वेन प्रतीयते तत् जगत् ब्रह्मणि अंतर्भवति यत् आभरणत्वेन अंगीकृतम् अभ्युपगतं तत् सुवर्णस्वभावे अंतर्भवति सुवर्णस्वरूपे अंतर्भवति यथा कथंचित् सुवर्णस्वरूपे आभरणम् अंतर्भावयितव्यम् आभरणं सुवर्णस्वरूपे अंतर्भावयितव्यं सुवर्णात् पृथक्ता निषेधितव्या सुवर्णात् तस्य पृथक्त्वं निषेधितव्यं पृथक्त्वं सत्ता वा प्रतीतिर्वा उभयमपि नास्ति जगत् सत्तारूपेण नास्ति प्रतीतिरूपेणापि ब्रह्मविहाय नास्ति आदौ सत्ता निषिध्यते आदौ अध्यारोपदृष्ट्या सत्ता निषिध्यते अपवाद प्रक्रिया अध्यारोपः एकः अपवादः एकः अध्यारोपः एकः प्रयत्नः इत्युक्ते स्टेप् इति आङ्ग्लायां वाण्यां वदन्ति फस्ट् स्टेप् अध्यारोप स्टेप् अध्यारोपप्रयत्नः अध्यारोपरूप उपदेशप्रयत्नः प्रयत्नः इत्युक्ते उपदेशरूपप्रयत्नः न तु क्रियाप्रयत्नः अध्यारोपरूपप्रयत्नेन तस्य वस्तुत्वं निषिध्यते प्रातीतिकत्वं साध्यते अपवादेन प्रातीतिकत्वमपि निषिध्यते प्रातीतिकत्वमपि निषिध्य ब्रह्ममात्रत्वं साध्यते कुतः यत् प्रतीयते तत्र पश्य अत्र यत् येन यत् प्रतीयते येन प्रतीयते यत् प्रतीयते इत्यस्य को अर्थः सुवर्णं यत् सुवर्णं प्रतीयते येन प्रतीयते इत्युक्ते येन रूपेण प्रतीयते यत् प्रतीयते इत्युक्ते येन रूपेण प्रतीयते येन रूपेण इत्यत्र को अर्थः प्रातीतिकरूपं यत् प्रतीयते सुवर्णं प्रतीयते केन रूपेण प्रतीयते जगदात्म आभरणात्मना प्रतीयते आभरणरूपेण प्रतीयते अत्र येन रूपेण प्रतीयते तत् यत् प्रतीयते ततो विलक्षणं न भवति ततो भिन्नं न भवति येन रूपेण प्रतीयते तत् प्रातीतिकरूपं
विद्यमानसुवर्णात् पृथक् न भवति। प्रातीतिकरूपं सुवर्णात् भिन्नं न भवति। अत एव प्रतीति इत्युक्ते को अर्थः? प्रतीति इत्युक्ते सुवर्णत्वं न जहाति। यत् सुवर्णत्वं न जहाति तदेव तस्य स्वरूपं नाम। प्रतीति इत्युक्ते को अर्थः? तद् वस्तुतः तथा नास्ति इत्यर्थः। प्रतीति इत्युक्ते को अर्थः? आभरणत्वेन प्रतीयते इति को अर्थः? वस्तुतः वस्तुतः तथा नास्ति इत्यर्थः। वस्तुतः आभरणरूपेण नास्ति, सुवर्णरूपेणैव अस्ति। प्रतीति इत्युक्ते को अर्थः? जगद्रूपेण प्रतीयते, जाग्रत् स्वप्नावस्थारूपेण प्रतीयते इति को अर्थः? वस्तुतः जाग्रद्रूपेण वा स्वप्नरूपेण वा नास्ति, वस्तुतः सुषुप्तिरूपेणैव अस्ति। वस्तुतः यद्रूपेण प्रतीयते तद् प्रातीतिकमेव रूपं, न तु विद्यमानरूपं। तत् प्रातीतिकरूपं, न तु विद्यमानरूपं। प्रतीतेः स्वरूपं किं? प्रतीतेः स्वरूपं प्रतीतिर्न भवति। पश्य, जगद्रूपेण प्रतीयते चेत् जगद्रूपेण न भवति। सर्परूपेण प्रतीयते, रज्जुरूपेण तिष्ठति। रज्जुरूपेण तिष्ठति, सर्परूपेण प्रतीयेत। सर्परूपेण प्रतीयेत, किन्तु सर्परूपेण न अवतिष्ठति। सर्परूपेण सतत्वं नास्ति, सर्परूपेण अस्तित्वं नास्ति, प्रतीतिः। यत् ಅಂದರೆ येन रूपेण प्रतीयते तत् स्वकीय विद्यमानात् पृथक् न भवति। विद्यमानं तु रज्जुरूपेण, रज्ज्वात्मना विद्यते, सर्पात्मना प्रतीयते। अत एव सर्परूपेण प्रतीयते, रज्ज्वात्मना तिष्ठति इति। प्रतीति इति शब्दस्य अर्थः येन रूपेण प्रतीयते तद्रूपेण नास्ति, अथवा तदेव किञ्चित् शब्दान्तरैरुच्यते यत् प्रतीयते तथा नास्ति। यत् प्रतीयते इत्युक्ते येन रूपेण प्रतीयते इति। यत् प्रतीयते इत्युक्ते येन रूपेण प्रतीयते, येन रूपेण प्रतीयते तद् प्रतीयमानरूपं, तत् विद्यमानरूपमेव। विद्यमानरूपं तु सद्रूपं तु सद्रूपमे ಅಂದರೆ यद्रूपेण तिष्ठति तदात्मना एव तिष्ठत्। अधुनापि सदात्मना ब्रह्मात्मना तिष्ठति एव, जगदात्मना प्रतीयते। ब्रह्मात्मना तिष्ठत् एव जगद्रूपेण प्रतीयते। जगद्रूपेण प्रतीतिकालेपि जगद्रूपेण नास्ति। पश्य, प्रातीतिककालेपि जगद्रूपेण नास्ति। प्रातीतिककालेपि जगद्रूपेण नास्ति। स एव अर्थः प्रतीयते इत्यस्य। प्रतीयते इत्यस्य को अर्थः? प्रतीयते इत्यस्य को अर्थः? प्रतीतिकालेपि तथा न, यथा प्रतीयते, येन रूपेण प्रतीयते तथा न विद्यते इत्यर्थः। प्रतीति इत्यस्य को अर्थः? प्रतीयते इत्यस्य को अर्थः? येन रूपेण प्रतीयते, यथा प्रतीयते तथा प्रातीतिककालेपि न तिष्ठति। प्रातीतिककालेपि यदात्मना तिष्ठति तथैव तिष्ठति। रज्ज्वात्मना तिष्ठति, प्रातीतिककालेपि सर्परूपं नास्ति। प्रातीतिककालेपि सर्परूपं नास्ति, रज्ज्वात्मनैव अस्ति इति अपवादः। अत्र पश्य, अयम् अपवादः। अत्र अध्यारोपः क्रियारूपेण न भवति। वेदान्ते सृष्टिः अध्यारोपः उपदेशार्थ अध्यारोपः, न तु क्रियारूपसृष्टिः। अद्वैतेतरे
सृष्टिं क्रियारूपं मन्यन्ते ईश्वरः संकल्पयति कथं मन्यन्ते पश्य ईश्वरः संकल्पयति ईश्वरः जानाति जानाति इत्युक्ते चिन्तयति चिन्तयति इत्युक्ते दर्शनं करोति ओहो ईश्वरः आदौ दर्शनं करोति जगत् स्रष्टव्यम् इति अनन्तरं संकल्पं करोति अनन्तरं सृजति इति अत्र ज्ञानमित्युक्ते दर्शनं संकल्पः सृष्टिः एतत् मनुष्येषु पृथक् पृथक् क्रिये दर्शनक्रिया संकल्पक्रिया सृष्टिक्रिया एताः क्रियाः पृथक् पृथक् भवतः क्रमेण पृथक् पृथक् भवन्ति क्रमेण भवन्ति कस्य मनुष्यस्य एताः क्रियाः पृथक् पृथक् भवन्ति दर्शनं संकल्पो न भवति संकल्पं क्रिया न भवति दर्शनात् संकल्पः अन्यः संकल्पात् क्रिया अन्या इति तिस्रः क्रियाः भवन्ति ते क्रमेण भवन्ति कुत्र मनुष्ये किन्तु ईश्वरस्य सृष्टिः मनुष्यवदिति न मन्तव्यम् ईश्वरस्य सृष्टिः मनुष्यवद् भवति इति न मन्तव्यं मनुष्यवत् इति न मन्तव्या तर्हि केन अंशेन ईश्वरस्य सृष्टिः मनुष्यसृष्टेः सकाशात् भिन्ना भवति मनुष्यसृष्टेः सकाशात् ईश्वरसृष्टिः अन्यादृशी भवति कथम् अन्यादृशी कथम् इति शास्त्रमेव उपदिशति ईश्वरसृष्टिः कथं पृथक् भवति आदौ दर्शनं संकल्पः सृष्टिरूपक्रिया च दर्शनं संकल्पः क्रिया एतत्त्रयं पृथक् पृथक् न भवतः आदौ मनुष्ये एतानि त्रीणि कर्माणि पृथक् भवन्ति ईश्वरसृष्टौ एतानि त्रीणि न भवन्ति क्रमेणापि न भवन्ति पश्य एतानि त्रीणि मनुष्ये क्रमेण भवन्ति आदौ दर्शनं दर्शनानन्तरमेव संकल्पो भवति संकल्पानन्तरं दर्शनं न भवति आदौ दर्शनमित्युक्ते ज्ञानं दर्शनमित्युक्ते ज्ञानम् आदौ ज्ञानं भवति ज्ञानानन्तरं संकल्पो भवति संकल्पानन्तरं क्रिया भवति क्रियानन्तरं संकल्पो न भवति संकल्प्य करोति कृत्वा न संकल्पयति संकल्प्य करोति अतएव एतानि त्रीणि कर्माणि क्रमेण भवन्ति मनुष्यजन्मनि ईश्वरे क्रमो नास्ति क्रमेण न भवन्ति इत्युक्ते को अर्थः क्रमेण न भवन्ति इत्युक्ते एतानि त्रीणि कर्माणि युगपदेव भवन्ति क्रमो नास्ति इत्युक्ते को अर्थः युगपत् भवन्ति युगपत् इत्युक्ते दर्शनं संकल्पः क्रिया च दर्शनं संकल्पश्च क्रिया च एतानि त्रीण्यपि कर्माणि युगपदेव भवन्ति युगपत् इत्युक्ते किमुच्यते पार्श्वे भवन्ति किं सैमल्टेनियस्लि युगपत् इत्युक्ते एकेन हस्तेन एकां क्रियां करोति द्वितीयेन द्वितीयां क्रियाम् एवं विविध अङ्गैः अत्र पश्य लौकिकाः युगपत् कर्माणि करोति इत्युक्ते को अर्थः तस्य विविध अवयवाः सन्ति कथं मनुष्यः बहुकर्माणि युगपदेव कर्तुं शक्नोति मनुष्यः बहूनि कर्माणि क्रमेण अकृत्वा युगपदेव कथं कर्तुं शक्नोति
युगपदेव कदा कर्तुं शक्नोति? यदा अनेकैः अङ्गैः विविधकर्माणि करोति तदेव युगपत् कर्तुं शक्यते। एकेन अङ्गेन एकं कर्म, अन्येन अङ्गेन अन्यं कर्म, अन्यत् कर्म, तृतीयेन अङ्गेन तृतीयं कर्म, एवं विविध अङ्गैः विविधकर्माणि करोति चेत् युगपदपि कर्तुं शक्यते। किन्तु परमात्मा युगपत् करोति इत्युक्ते त्रीणि कर्माणि पृथक् सन्ति इति नार्थः। परमात्मनि एतानि पृथक् विविध अवयवैः न क्रियन्ते, एतदपि भेदः। मनुष्यसृष्टेः सकाशात् ईश्वरस्य भेदः कथं भवति? ईश्वरस्य भेदः, ईश्वरस्य सृष्टेः भेदः कथमस्ति? आदौ क्रमो नास्ति, युगपत् भवन्ति। एतानि कर्माणि युगपत् भवन्ति, युगपदपि विविध अङ्गैः न भवन्ति। कुतः? परमात्मनः अङ्गरहितत्वात्, अवयवरहितत्वात्। कुतः? सदेव सौम्य इदमग्र आसीत्। आदौ किमुक्तम्? आत्मा एव इदमग्र आसीत्। आत्मा किं? चैतन्यस्वरूपं परमात्मा, सच्चिदानन्दस्वरूपं परमात्मा एक एव आसीत्। सच्चिदानन्दं परमात्मा अद्वितीयमासीत्। तत्र अवयवानि नासन्, तत्र विविध अवयवाः अवयवः पुल्लिङ्गः, अङ्गं नपुंसकलिङ्गम्, अङ्गानि अथवा अवयवाः, अवयवाः इति पुल्लिङ्गो वक्तव्यः। अवयवाः नासन्। कुतः? श्रुत्यैव ज्ञायते। तत् वाक्यमुक्तं खलु, अपाणिपादो जवनो गृहीता पश्यत्य चक्षुश्च सशृणोत्यकर्मः। पश्यति अचक्षुः, शृणोति अश्रोत्रम् अकर्णः। इन्द्रियेण विना, चक्षुषा विना पश्यति, कर्णेन विना शृणोति, मनसा विना चिन्तयति, कर्मेन्द्रियैर्विना कर्म करोति। अस्य को अर्थः? अस्य को अर्थः? परमात्मनः कर्माणि विविध अवयवैः न भवन्ति। परमात्मनः एतत् उपनिषदा उच्यते। कुतः? उपनिषदा अत्र अपौरुषेयमुच्यते। नो चेत् मनुष्यः अनुमानप्रमाणेन ईश्वरस्वरूपं निर्णेष्यति चेत्, अनुमानप्रमाणेन ईश्वरस्वरूपं निर्णेष्यति चेत् किं भवति? लोके यथा दृश्यते तथैव ईश्वरे कल्पयति। लोके कर्माणि क्रमेण भवन्ति, विविध अवयवैः भवन्ति। मनुष्यजन्मनि विविध कर्माणि एकेनैव अवयवेन विविध कर्माणि युगपत् कर्तुं शक्यन्ते। किम्? एकेन अवयवेन अनेक कर्माणि, एकेन अवयवेन अनेक कर्माणि युगपदेव कर्तुं शक्यन्ते किं? न शक्यन्ते। कुतः? लोके तथा नास्ति। लोके तथा नास्ति। अतएव अनुमानप्रमाणेन किं कुर्वन्ति? लोके यथा विद्यते तथैव कल्पयन्ति। अतएव अनुमानप्रमाणेन ब्रह्मस्वरूपं ज्ञातुं न शक्यते। अनुमानप्रमाणेन ब्रह्मस्वरूपं ज्ञातुं न शक्यते इति। अतएव अनुमानानुगुण्येन ईश्वरस्य कल्पना न कर्तव्या। अनुमानप्रमाणेन ईश्वरस्य कल्पना न कर्तव्या। अतएव ईश्वरस्वरूपं श्रुत्युक्तविधया एव ज्ञातव्यं। यथा श्रुतिरुपदिशति तथैव ज्ञातव्यम्। अत्र जानाति, इच्छति, करोति। ज्ञानम् इत्युक्ते दर्शनं, संकल्पः, क्रिया च। दर्शनं, संकल्पः, क्रिया च एतानि त्रीणि क्रमेण न भवन्ति। अतएव कालापेक्षा नास्ति। कुतः? कालस्यापि सृष्ट्यन्तर्गतत्वात्। कालोपि सृष्ट्यन्तर्गतः। कालोपि सृष्टौ अन्तर्भवतीति। काले क्रमेण ईश्वरो न सृजति। काले
क्रमेण क्रमः कालमपेक्षते, क्रमः कालमपेक्षते अथवा क्रमस्यैव नामान्तरं कालो नाम, एवं किल? क्रमस्यैव नामान्तरं कालो नाम, कालः कः? क्रमः एव। क्रमबुद्धिः कालः, कालबुद्धिः क्रमः। क्रमो नाम कः? क्रमो नाम कालः एव, कालो नाम क्रमः एव। अत एव क्रमेण सृजति इत्युक्ते काले एकस्यानन्तरम् अन्यत् अस्तु नाम कालेन क्रमेण, कालेन अथवा क्रमेण उभयोरेक एव अर्थः। कालेन न सृजति, काले न सृजति, क्रमेण न सृजति, तर्हि कथं सृजति? युगपत् सृजति इति मन्यामहे। यदि युगपत्वं ब्रह्मणः सृष्टेः युगपत्वं मन्यामहे, युगपत्वं चेत् भिन्नावयवैः तथा कर्तुं शक्यते। अत्र परमात्मनः विविध अवयवाः न सन्ति। अवयवरहितस्य ज्ञानं, ज्ञानमित्युक्ते दर्शनं, संकल्पः। दर्शनार्थं पृथक् अवयवो नास्ति। दर्शनार्थं पृथक् अवयवः, संकल्पाय द्वितीयोऽवयवः, क्रियार्थं पृथक् अवयवः। संकल्पार्थं बुद्धिः, ज्ञानार्थं बुद्धिः, संकल्पार्थं मनः, क्रियार्थं कर्मेन्द्रियाणि, देहः इति परमात्मनि देहः भिन्नः, मनः भिन्नः, बुद्धिर्भिन्ना इति नास्ति। कुतः? परमात्मनि बुद्धिः, मनः, देहः इति त्रयो अवयवाः न सन्ति। परमात्मा आकाशवन् निरवयवः चैतन्यमात्रः। परमात्मा आकाशवत्, आकाशे अवयवाः सन्ति किं? घटाकाशः, अपवरक आकाशः। अपवरकम् इत्युक्ते प्रकोष्ठः, अथवा अपवरक इत्युक्ते गूडु इति वदन्ति खलु कन्नडभाषायां, गूडु इति। अपवरक इत्युक्ते गूडु, अपवरक आकाशः। मठाकाशः, मठ इत्युक्ते प्रकोष्ठः। गृहाकाशः, घटाकाशः इति आकाशभेदः यो दृश्यते स तु कल्पितः। तत्र अवयवभेदो नास्ति, अवयवभेदो नास्ति। यस्य आकारः अस्ति तस्यैव अवयवभेदो अस्ति। आकारभेदः अवयवभेदः नास्ति। सर्वस्यापि एकरूपत्वात्, एकाकारत्वात्, आकाशवन्निराकारत्वात् तस्य अवयवभेदो नास्ति। अत एव ज्ञानं येन पश्यति, येन दर्शनं करोति, तेनैव संकल्पो भवति। येन संकल्पञ्च दर्शनञ्च भवति, तेनैव सृष्टिरपि भवति। अधुना अवगतम्। अत्र ज्ञानार्थं पृथगवयवः, संकल्पाय पृथगवयवः, क्रियार्थं पृथगवयवो नास्ति। अवगतं? ज्ञानार्थं बुद्धिः, संकल्पार्थं मनः, क्रियार्थं देहः इति पृथक् पृथक् अवयवाः ईश्वरे न सन्ति। किन्तु एतानि सर्वाण्यपि कर्माणि अवयवरहितेनैव एकस्वरूपेण परमात्मना क्रियन्ते। अवयवरहितेन कथं क्रियन्ते? अवयवरहितेन आकाशेन कथं क्रियते? अवयवरहितः आकाशः चलति, अवयवरहितः आकाशः चिन्तयति, अवयवरहितः आकाशः जानाति। कर्तुं शक्नोति किम्? अवयवरहितो आकाशः चिन्तयति, अवयवरहितो आकाशः चलति। आकाशश्चलति किं? चलन्निव कदाचित् भाति। आकाशः चलन्निव भाति। यथा नौकया
नौकया गच्छन् पुरुषः तीरस्थितं तटे विद्यमानं वृक्षं चलन्निव पश्यति। नौकायां गच्छन् पुरुषः तटस्थितं वृक्षं चलन्तं पश्यति। यद्यपि वृक्षः अचलः तथापि वृक्षः चलन्निव भाति। तर्हि चलनरहितो वृक्षः चलति चेत् केन अवयवेन चलति? वृक्षे चलनाय इन्द्रियमस्ति किं? पादौ स्तः किं वृक्षे? पादाभ्यां चलति किं वृक्षः? पादाभावे चलनं कथं भवति? पादाभावे वृक्षस्य चलनं कथं भवति? दृश्यते खलु कथं पादाभावे कथं चलति न जानीमः। अयम् एवम् उत्तरं वदति। एवं प्रश्ने कृते पादाभावे चलनं कथं करोति? अत एव चलनं नास्ति इति आक्षेपे कृते पद्भ्यामेव चलितुं शक्यं। पादाभावे कथं चलति? अत एव पादाः सन्ति किं पृष्ठे सति? न सन्ति। पादौ न स्तः। कस्य? वृक्षस्य पादौ न स्तः। तर्हि पादाभावे कथं चलति? अत एव चलनं नास्ति इति सिद्धान्तिना उक्ते। पूर्वपक्षी वदति अहो पादौ न स्तः इति जानामि, किन्तु तथापि चलनमस्ति। कथं चलनमस्ति? पादाभावे चलनं कथं? पादाभावे चलितुं शक्नोति किं? दर्शय कश्चन कमपि। पादरहितो चलति इति। जलं चलति इति। जले प्रवाहस्वभावो अस्ति। प्रवाहपि चलनमेव। तत्र प्रवाहानुकूलः तस्य आकारो अस्ति। जले प्रवाहानुकूल आकारः अस्ति। स प्रवाहानुकूलः यो आकारः सोऽपि पादवतेव अस्ति। प्रवाहानुकूलः यो आकारः, प्रवाहानुकूल आकारः जले अस्ति, सोऽपि पाद एव। जले विद्यमानः आकारः सोऽपि पादः एव। अत एव चलनानुकूलः। अत्र अस्मत् भारतीयशास्त्रेषु पादः एव पादः नोच्यते, आकारोऽपि पादः। आकारस्य परिवर्तनं पादः। तत्र जलस्य स्थिरः आकारः न भवति। यस्मिन् पात्रे किमुच्यते? पूरयामः। यस्मिन् पात्रे जलं पूरयामः तत् पात्रस्य आकारं धारयति जलं। यस्मिन् पात्रे जलं पूरयामः तत् पात्रस्य आकारं जलं धारयति। अनेन किं सिद्ध्यति? जलस्य यद्यपि रूपं नास्ति, रूपमित्युक्ते आकारः, आकारो नास्ति। रूपशब्दस्य अर्थः संस्कृते आकारोऽपि भवति, वर्णोऽपि भवति। अत्र पश्य, संस्कृते शास्त्रेषु, अस्मत्शास्त्रेषु रूपशब्दस्य अर्थः आकारो भवति, वर्णोऽपि भवति। अत्र जलस्य आकारः अस्ति न वा? आकारः नास्ति। तर्हि पात्रे स्थापिते सति, पात्रे पूरिते सति पात्राकारं कथं धारयति? सत्यं पात्राकारं धारयति। पात्राकारं धारयति चेत् आकारो अस्ति। पात्राकारं धारयति चेत् आकारः जलस्य अस्ति। सत्यम् अस्ति इति वदति। एवमेवं जलस्य आकारो अस्ति। आकारः अस्ति चेत् आकारो नास्ति इति कथमुच्यते? त्वया आकारो नास्ति इति? अहो, आकारो नास्ति तथापि अस्ति इति। आकारो नास्ति तथापि अस्ति इति इत्यस्य को अर्थः? आकारो नास्ति तथापि अस्ति। किमयं विरोधो न भवति? किन्तु अस्ति, किन्तु आकारो नास्ति। तर्हि पात्रे स्थापिते सति पात्राकारं धारयति। तर्हि पुनः धारयति कथम्? अहं न जाने। आकारो नास्ति तथापि अस्ति, एतावदेव जाने। तस्य अर्थः कः?
सः वक्तुं न जानाति, अनुभवे अस्ति किन्तु वक्तुं न जानाति। अशिक्षितः अनुभवति किन्तु तथा वक्तुं विविच्य वक्तुं न जानाति, विविच्य वक्तुं न जानाति। अनुभवो अस्ति, साक्षात् अनुभवः अस्ति, विवेकपूर्वक अनुभवो नास्ति। अत्र विवेकपूर्वक अनुभवः इत्युक्ते ज्ञानं, तस्य विवेकपूर्वक अनुभवो नास्ति। तदर्थं शास्त्रोपदेशः अपेक्षितः। शास्त्रम् उपदिशति, वस्तुतः आकारो नास्ति, प्रयत्नेन आकारो जायते इत्युक्ते स्थिर आकारो नास्ति इत्यर्थः। यथा अन्यपदार्थानां घनपदार्थानां स्थिरः आकारः अस्ति, तथा स्थिराकारो नास्ति। आकारः परिवर्तनशीलः परिणामशील आकारो अस्ति। एवं किल? तत् परिवर्तनमेव। तत् अस्थिर आकारः चलनस्य कारणं भवति। तस्य जलं प्रवहति खलु, प्रवाहार्थं कः पादः? प्रवाहम् इत्युक्ते चलनं, चलनाय पादः कः? तस्य पादः कः इत्युक्ते आकारपरिवर्तनमेव। अस्थिर आकार एव। आकारपरिवर्तनस्य को अर्थः? अस्थिर आकारः। अस्थिर आकार एव तस्य पादः। एवम् अस्मत् शास्त्रीयप्रक्रिया एवं भवति। अस्थिर आकारः एव, अस्थिराकारः सन्धिकार्यः, अस्थिराकारः एव तस्य पादः। जलस्य पादः कः? जलस्य पादाः सन्ति न वा? जलस्य पादः अस्ति, एकैव पादः, अत एव एकेन पादेन चलति। अस्थिराकारः एव तस्य पादः। अथवा पूर्वाकारः एकः पादः, अनन्तराकारः द्वितीयः पादः। अत एव तत्क्षणं नूतनपादं सृष्ट्वा चलति। पादः इत्युक्ते पूर्वाकारः एकः पादः, अनन्तराकारः द्वितीयः पादः। क्रमेण आकाराः जायन्ते, क्रमेण पादाः जायन्ते। पूर्वाकारः एकः पादः, अनन्तरकाले जायमानः द्वितीयः पादः। एवं तत्क्षणे आकारः जायते, पादः जायते, अनन्तरक्षणे पादः नश्यति, द्वितीयो पादः जायते, पूर्वपादः नश्यति, तृतीयो पादो जायते, द्वितीयः नश्यति। एवं क्षणक्षणेन नूतनपादः जायते, पूर्वपादः नश्यति, नूतनपादः जायते, पूर्वपादः नश्यति। अयं तु अस्मत् वैदिकभाषा। अस्मत् वेदान्तिनाम्, अस्मत् न केवलं वेदान्तिनां, भारतीयदार्शनिकानाम् इयं भाषा। आधुनिक सैन्स् किं वक्ति इति न जाने, किन्तु अस्मत् प्राचीनभाषा एवमस्ति। अत एव अस्मत् शास्त्रानुगुण्येन वदामि। तर्कशास्त्रं, साङ्ख्यशास्त्रम् अथवा अस्मत् दर्शनानि एवं वदन्ति, एवमेव चिन्तां कुर्वन्ति, चिन्तनं शास्त्रविचारम् एवं कुर्वन्ति। अस्मत् शास्त्रानुगुण्येन विचारं वदामि। तत् आधुनिकविज्ञानशास्त्रं किं ब्रूते? एतत् तुलयित्वा, एतत् उभयशास्त्रे प्राच्यशास्त्रं पाश्चात्यशास्त्रं तुलयित्वा त्वमेव निश्चिनु। अहं तु अस्मत् शास्त्रमेव वदामि। अत एव जलस्यापि पादमस्ति, वृक्षस्य पादं नास्ति। अत्र पश्य, मनुष्यस्य प्राणिनां पादौ स्तः, अत एव ते चलन्ति। जलस्यापि तात्कालिकपादमस्ति, जलस्य पादौ तात्कालिकौ स्तः। पादं धारयित्वा तात्कालिकपादं धृत्वा चलति, अनन्तरं तत्पादं नाशयति, पुनः पादं धारयति चलति, पुनः पादं धारयति चलति। एवम् अनुक्षणमेव पादं धृत्वा चलति, धृत्वा चलति, पुनः तत् उपसंहरति, पूर्वपादम् उपसंहरति, उत्तरपादं जनयति। एवं तस्य तात्कालिकपादौ स्तः इति। ಇದು ನಮ್ಮ ಭಾಷೆ,
ಆಧುನಿಕರು ಏನು ಹೇಳಿ, ಬಟ್ ಇದು ಅನುಭವಾನುಸಾರವಾಗಿದೆಯೋ ಇಲ್ಲವೋ ತಪ್ಪೋ ಹೇಳು. ಇದು ನಮ್ಮ ಭಾಷೆ, ನಮ್ಮ ಭಾರತೀಯ ಭಾಷೆ. ಅತಯೇವ ಜಲಸ್ಯ ಪಾದೌ ಸ್ತಃ ಮನುಷ್ಯಸ್ಯ ಪ್ರಾಣಿನಾಂ ಪಾದೌ ಸ್ತಃ ಅತಯೇವ ಚಲಂತಿ. ವೃಕ್ಷಃ ಕಥಂ ಚಲತಿ ಪಾದಾಭಾವೆ. ವೃಕ್ಷಃ ಪಾದಾಭಾವೆ ಚಲತಿ ಇತಿ ಕಥಂ ಅಯಂ ಪೂರ್ವಪಕ್ಷಿ ಆಕ್ಷಿಪತಿ. ಪಾದೌ ನ ಸ್ತಃ ಕಿಂತು ಚಲತಿ, ಅಹಂ ಪಶ್ಯಾಮಿ ಚಲತಿ. ಅಹೋ ಪಾದಾಭಾವೇಪಿ ಚಲತಿ ಚೇತ್ ತದ್ ಅಧ್ಯಾರೋಪಃ. ಪಾದಾಭಾವೇ ಹಿ ಚಲನಂ ದೃಶ್ಯತೆ ನ ತು ವಸ್ತುತಃ ಅಸ್ತಿ. ಪ್ರಾಣಿಷು ಚಲನಮಸ್ತಿ ವಸ್ತುತಃ ಏವ ಅಸ್ತಿ. ಜಲೆ ಅಪಿ ಚಲನಮಸ್ತಿ ವಸ್ತುತಃ ಅಸ್ತಿ. ವೃಕ್ಷೇ ಚಲನಂ ಅಸ್ತೀತಿ ನ ಪ್ರತೀಯತೆ ವಸ್ತುತಃ ನಾಸ್ತಿ. ವೃಕ್ಷೇ ಚಲನಂ ಪ್ರತೀಯತೆ ವಸ್ತುತಃ ನಾಸ್ತಿ. ಅತಯೇವ ಅವಿದ್ಯಮಾನಮಪಿ ಪಾದಾಭಾವೇಪಿ ಪ್ರತೀಯತೆ ಚೇತ್ ಅಧ್ಯಾರೋಪಃ ಉಚ್ಯತೆ. ಇದು ನಮ್ಮ ಭಾಷೆ, ಅಧ್ಯಾರೋಪಃ. ಅತಯೇವ ಈಶ್ವರೇ ಜಗತ್ ಸೃಷ್ಟಿ ಅಧ್ಯಾರೋಪಃ. ಕುತಃ ಜ್ಞಾನಂ ಸಂಕಲ್ಪಃ ಕ್ರಿಯಾ ಚ. ಜ್ಞಾನಂ ಸಂಕಲ್ಪಃ ಕ್ರಿಯಾ ಚ ಏತೇನೈವ ಜಗತ್ ಸೃಜತಿ. ಕಿಂತು ಏತಾನಿ ಕರ್ಮಾಣಿ ಈಶ್ವರೇ ನ ಸಂತಿ ಅವಯವಾಭಾವಾತ್. ತಥಾಪಿ ಏತತ್ ಸರ್ವಂ ಪ್ರತೀಯತೆ. ಪ್ರತೀಯತೆ ಇತ್ಯುಕ್ತೆ ಕಲ್ಪಿತ. ಸೃಷ್ಟಿತ್ವಂ ಕಲ್ಪಿತಂ. ಈ ಸಚ್ಚಿದಾನಂದ ಸ್ವರೂಪೇ ಪರಮಾತ್ಮನಿ ಜಗತ್ ಪ್ರತೀಯತೆ ಯಥಾ ಸ್ವಪ್ನಃ ಪ್ರತೀಯತೆ ಅಸ್ಮಾಸು ತಥೈವ ಜಗತ್ ಪರಮಾತ್ಮನಿ ಪ್ರತೀಯತೆ. ಸಮಯೋ ಜಾತಃ. ಓಕೆ, ಅವಶಿಷ್ಟಂ ಅಗ್ರೆ ವಕ್ಷ್ಯಾಮಿ. ಅಯಂ ತು ಅಸ್ಮಾಕಂ ವಿಚಾರಃ. ಅಸ್ತು, ಸಮಯೋ ಜಾತಃ. ಕೇಳಿಸ್ತಾ ಇದೆಯಾ? ನನಗೆ ಗೊತ್ತಾಗ್ತಾ ಇಲ್ಲ. ಓಕೆ. ಇವತ್ತಿಂದು ಅರ್ಥವಾಯಿತಲ್ಲ? ಇವತ್ತಿಂದ ನಮ್ಮ ಭಾಷೆ. ಈ ನಮ್ಮ ಭಾಷೆಯನ್ನು ನಮ್ಮ ಆಧುನಿಕ ಇವರಿಗೆ ಏಕೆ ಹೇಳಬಾರದು? ನಮ್ಮ ಸೈನ್ಸ್ ಅಂದರೆ ನಾವು ಹೀಗೆ ಹೇಳ್ತೀವಿ. ಇದರಲ್ಲಿ ಹೇಳುವ ಭಾಷೆ ಬೇರೆ ಇದೆ, ಹೇಳುವುದರಲ್ಲಿ ತಪ್ಪಿಲ್ಲ. ಏನು ಅಂಧವಿಶ್ವಾಸ ಏನಾದರೂ ಇದೆಯಾ ಇಷ್ಟುವರೆಗೆ ಹೇಳಿದರಲ್ಲಿ? ಹಲೋ, ಆಯಿತು, ಓಕೆ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ.